केन्द्रीय गृहमंत्री अमित शाह बिहार यात्रायाम् अस्ति। गृहमंत्री अद्य पटनायां सशस्त्र सीमाबलस्य भवनस्य करिष्यति शिलान्यासम्। नवादा जनपदस्य हिसुआ नगरे सार्वजनिकसभां च सम्बोधयिष्यति। गांधीनगरे अद्य द्वितीयम् ऊर्जा संक्रमण कार्यसमूहोपवेशनमारप्स्यते। त्रिदिवसीयोपवेशने ऊर्जा रूपान्तरण संबद्ध विभिन्न प्रकरणेषु भविष्यति विस्तृता चर्चा। पश्चिमबंगाले सिलिगुड़ी नगरे G20 इत्यस्य प्रचल्यमानं पर्यटन कार्यसमूहोपवेशनम् औपचारिकरूपेण अद्यारप्स्यते। केन्द्रीय पर्यटनमन्त्री उद्घाटनसत्रं सम्बोधयिष्यति। नववित्तीय वर्षस्य प्रथमे दिवसे आर्थिकस्तरे शुभावः सूचना प्राप्ता। वित्तवर्षे 2022-23 तमे वस्तु सेवाकर संग्रह आहत्य 18.10 कोटि रूप्यकाणि आसन्। पाकिस्ताने महार्घतास्तरः आकाशं स्पृशति। मुद्रास्फीतिः 35% अधिकम्। देशे अन्नस्य महदभावः। अन्नवितरणकेन्द्रेषु सहस्रशः जनानां सम्मर्दकारणेन संक्षोभः। प्रायः 16 जनाः मृताः। ह्यः क्रीडितायां स्पर्धायां पंजाब किंग्स दलेन KKR दलं 7 धावनाङ्कैः पराजितम्। तत्रैव लखनऊ सुपर जॉयंट्स दलेन दिल्ली कैपिटल दलं 50 धावनाङ्कैः पराजितम्। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् GD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। केन्द्रीय गृह सहकारिता मन्त्री अमित शाह अद्य बिहार यात्रायाम् अस्ति। गृहमंत्री अमित शाह पटनायाः दीघा इत्यत्र सशस्त्र सीमाबलस्य कार्यक्रमे सम्मिलितः भविष्यति। एतदनन्तरम् अमित शाह अद्य नवादा नगरस्य हिसुआ इत्यत्र एकां जनसभां सम्बोधयिष्यति। गृहमंत्री सशस्त्र सीमाबलस्य विभिन्न प्रतिष्ठानानाम् उद्घाटनं शिलान्यासं च करिष्यति। प्रधानमंत्री नरेन्द्र मोदी सेनात्रयस्य दलाध्यक्षेभ्यः कथितवान् यत् ते नूतनाह्वानानां कृते सदैव सज्जाः भवेयुः। भोपालनगरे संयुक्तदलाध्यक्षाणां सम्मेलनस्य समापनसत्रे असौ सुरक्षास्थितेः, सैन्यसज्जतायाः, कार्याणां च समीक्षां कृतवान्। रक्षाप्रमुखः जनरल अनिल सिंह चौहानः आवर्षं प्रचल्यमानेषु विविध सम्मेलनविषयेषु विचारविमर्शाय प्रधानमन्त्रिणे सूचनां प्रदत्तवान्। अस्मिन् अवसरे प्रधानमन्त्री राष्ट्रनिर्माणे आपत्समये च मानवीय सहायतां प्रदातुं सशस्त्रसेनायाः भूमिकां प्रशंसितवान्। सम्मेलनस्य अन्तिमे दिवसे आंकिकीयकरणविषये आत्मनिर्भरतायाम् अद्य अग्निवीराणां नियुक्तिपरेषु विषयेषु चर्चाः जाताः। त्रिदिवसीय सम्मेलने सेनात्रयस्य उच्चाधिकारिणः भागं गृहीतवन्तः। सम्मेलनस्य आरम्भः मार्च मासस्य 30 दिनाङ्के अभवत् आसीत्। भारतस्य G20 अध्यक्षतायां द्वितीय ऊर्जा संक्रमण कार्यसमूहोपवेशनम् अद्य गांधीनगरे आरप्स्यते। त्रिदिवसीयोपवेशने ऊर्जा परिवर्तन संबद्धेषु विविध विषयेषु विस्तृत विमर्शः भविष्यति। अस्मिन् त्रिदिवसीयोपवेशन अवधौ वैश्विक हाइड्रोजन पारिस्थितिक तंत्रस्य ऊर्जा संक्रमणस्य च प्रवर्धनं प्रति नवीकरणीयोर्जापूर्ति श्रृंखला विषये कार्यक्रमाः अपि आयोजयिष्यन्ते। एतेषां कार्यक्रमाणां माध्यमेन स्वीकृतानां सफलानाम् उपक्रमाणां विषये प्रतिनिधयः स्वानुभवान् कथयिष्यन्ति।
एतदतिरिक्तम् उपवेशने उपस्थिताः प्रतिनिधयः गिफ्ट सिटी, दण्डीकुटीर, मोढेरा, सूर्यमन्दिरम् इत्येतेषां स्थलानां यात्रां करिष्यन्ति। सममेव एते गुजरातस्य समृद्ध सांस्कृतिकरिक्थमपि द्रक्ष्यन्ति। पश्चिमबंगाले सिलीगुड़ी-नगरे G20 इत्यस्य प्रचल्यमानं पर्यटनकार्यसमूहोपवेशनम् औपचारिकरूपेण अद्यारप्स्यते। केन्द्रीय पर्यटनमन्त्री उद्घाटनसत्रं सम्बोधयिष्यति। अस्मिन् उपवेशने 30,000 प्रतिभागिनः भागं गृह्णन्ति, येषु G20 इत्येतस्य समूहस्य सदस्यानाम् आमन्त्रितानां देशानाम् अन्ताराष्ट्रियसङ्घटनानां च प्रतिनिधयः, उद्योगसहभागिनः, राज्यपर्यटनं, स्थानीयपर्यटनसञ्चालकाः च सम्मिलिताः सन्ति। नववित्तीयवर्षस्य प्रथमे दिवसे आर्थिकस्तरे शुभावः सूचना प्राप्ता। मार्च मासे वस्तु सेवाकरस्य राजस्वसङ्ग्रहः 1.6 लक्षकोट्यधिकरूप्यकाणि अस्ति। अयं सङ्ग्रहः गतवर्षस्य मार्च मासस्य 95,240,000,000,000 तुलनायां 13% अधिकमस्ति। यह वस्तु सेवाकरस्य आरम्भानन्तरम् अधुना यावत् द्वितीयः बृहत्तमः सङ्ग्रहः अस्ति। वित्तमन्त्रालयपक्षतः प्राप्तवृत्तानुसारं वित्तवर्षस्य 2022-23 तमस्य अन्तिमे मासे अर्थात् मार्च मासे वस्तु सेवाकर संग्रहः 1,60,22,000,000,000 आसन्। वस्तु सेवाकर राजस्व संग्रह अनारतं 14 मासे 1.4 लक्षकोटिरूप्यकाणि वर्तते। भाजपेति दलस्य प्रवक्ता सुधांशु त्रिवेदी वार्ताहर सम्मेलने उक्तवान् यत् दिल्ल्याः केजरीवाल प्रशासनं भ्रष्टतममिति। जो अपने को कट्टर ईमानदार कहते थे वो अब भ्रष्टतम भ्रष्ट सिद्ध होते जा रहे हैं। इसलिए कोई ना कोई तो स्वांग रचना ही है। इसलिए यह विषय जिसको लेकर एक बार फिर उनको गुजरात में कोर्ट से फटकार लगी है, जो कि उनकी प्रवृत्ति के अनुरूप भी है। ये ऐसे व्यक्ति हैं जो एक नहीं अनेक बार कोर्ट के द्वारा डांट फटकार पा चुके हैं, माफी मांग चुके हैं। इसलिए विषय प्रधानमंत्री जी की डिग्री का नहीं था, विषय तो इनके भ्रष्टाचार का था। ये उसके ओट में उसे छुपाना चाहते थे। प्रधानमंत्री नरेंद्र मोदी प्रतिमासं जनैः समं साक्षात् संवादं साधयति। डीडी न्यूज़ वाहिन्यां मासानाम् अन्तिमे रविवासरे मन की बात इति कार्यक्रममाध्यमेन प्रधानमंत्री देशवासिभिः समं साक्षात् संवादं करोति। एषः कार्यक्रमः 14-2000 वर्षे अक्टोबर मासस्य 14 तिथौ आरब्धः जातः। अवधेयं यत् अस्य मासस्य अप्रैल मासान्ते रविवासरे अस्य कार्यक्रमस्य 100तमी श्रृङ्खला प्रसारयिष्यते। मन की बात इत्येतस्य कार्यक्रमस्य कतिपयांशाः अस्माभिः अद्य प्रस्तोष्यन्ते। प्रवर्तमानशताब्द्याः 17 वर्षे सेप्टेम्बर मासे प्रसारितशृङ्खलायां प्रधानमन्त्रिणा देशवासिनः भारतभ्रमणार्थम् उक्तमासीत्। महात्मा गांधी, लोकमान्य तिलक, स्वामी विवेकानंद, हमारे पूर्व राष्ट्रपति अब्दुल कलाम जी, अगर उनकी बातों में देखोगे तो एक बात आती है कि जब उन्होंने भारत भ्रमण किया तब उनको भारत को देखने समझने में और उसके लिए जीने मरने के लिए एक नई प्रेरणा मिली। ये सभी महापुरुष भारत का व्यापक भ्रमण किया। अपने कार्य के प्रारंभ में उन्होंने भारत को जानने समझने का प्रयास किया, भारत को अपने आप में जीने की कोशिश की। क्या हम हमारे देश के भिन्न भिन्न राज्यों को, भिन्न भिन्न समाजों को, समूहों को, उनके रीति रिवाजों को, उनकी परंपरा को, उनके पहरवेश को, उनके खान पान को, उनकी मान्यताओं को एक विद्यार्थी के रूप में सीखने का, समझने का, जीने का प्रयास कर सकते हैं? संस्कृतस्य शृंगेरीस्थ प्रतिष्ठितेन संस्कृत महाविद्यालयेन सद्य एव अखंड रामायण पारायणं यत्र पारिशतं छात्राः 7 दिनान्तराले अनुदिनं प्रतिकाण्डस्य पारायणं कुर्वन्ति। केन्द्रीय संस्कृत विश्वविद्यालयस्य कर्नाटक राज्यस्य राजीव गांधी परिसरीयाः इमे छात्राः संस्कृत संरक्षण संकल्प परिबद्धाः सन्ति।
सहैव शास्त्रसंवर्धनदिशि रामायणस्य सस्वर सौष्ठवपाठपूर्वकं देशे अन्यान् संस्कृतप्रेमिणाम् उत्साहवर्धनं कुर्वन्तः दृश्यन्ते। वाराणस्यां सद्य एव 6ठी अखिल भारतीय वाक्स्पर्धा आयोजिता, यत्र देशस्य अनेक प्रान्तेषु आचार्य सान्निध्यपूर्वकं छात्रैः सह शास्त्रस्पर्धां भागग्रहणम् अकुर्वन्। वाराणसी सकल विद्या राजधानित्वेन संस्कृत संवर्धिका इति रूपेण प्रथिता अस्ति। अतः इयं स्पर्धा अत्र काश्याम् आयोजिता कुलपतिना आचार्य श्रीनिवास वरखेडी वर्येण सूचिता। अस्यां शृंगेरी परिसरेण प्रथमं स्थानम् अधिगतम्। पाकिस्ताने महार्घतास्तरः आकाशं स्पृशति। मुद्रास्फीतिः 35% अधिकं वर्तते। देशे अन्यस्य तत्र महद् अभावः दृश्यते। वितरणकेन्द्रेषु जनानां सम्मर्दः कारणेन संक्षोभः प्रायः 16 जनाः तत्र मृताः सन्ति। रूसदेशः पुनरेकवारं संयुक्तराष्ट्रसुरक्षापरिषदः UNSC इत्यस्य अध्यक्षरूपेण चितः। संयुक्तराष्ट्रसुरक्षापरिषदः अध्यक्षतां निध्याय यूक्रेनदेशः कतिपयदिवसेभ्यः अनवरतं रूसस्य विरोधं कुर्वन् आसीत्। यूक्रेनपक्षतः सर्वेभ्यः सदस्यदेशेभ्यः रूसः संयुक्तराष्ट्रसुरक्षापरिषदः अध्यक्षताम् अवरोद्धुम् आग्रहः अपि कृतः आसीत्। परिषदः 15 सदस्येषु प्रत्येकसदस्यः एकमासस्य कृते चक्रानुसारम् अध्यक्षतां नित्यं करोति। अन्तिमवारं रूसदेशस्य 2022 वर्षे फरवरी मासे अध्यक्षपदस्य दायित्वं कृतमासीत्। यूक्रेनदेशस्य याचनानुसारम् अमेरिकादेशेन कथितं यत् रूसदेशः सुरक्षापरिषदः एकः स्थायी सदस्यः अस्ति। एतदर्थं संयुक्तराष्ट्रस्य अध्यक्षतादायित्वाय ते अवरोद्धुं न शक्नुवन्ति। ह्यः IPL इति क्रिकेट प्रतिस्पर्धायां क्रीडिते एकस्मिन् द्वन्द्वे पंजाब किंग्स दलेन कोलकाता नाइट राइडर्स दलं डकवर्थ लुइस इत्यनेन नियमेन 7 धावनाङ्कैः पराजितम्। तत्रैव लखनऊ सुपर जॉयंट्स दलेन दिल्ली कैपिटल दलं 50 धावनाङ्कैः पराजितम्। भारतीय बैडमिंटन क्रीडिका PV सिन्धुः मैड्रिड मास्टर्स इत्येतस्याः प्रतिस्पर्धायाः निर्णायकचक्रे प्रविष्टा। ह्यः क्रीडिते उपान्त्यचक्रे PV सिन्धुः जापानस्य यिओ जियामिन् इत्येतां 24-22-20-20 इत्याङ्कअन्तरालेन पराजितवती। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।